अथ चतुर्विंशोऽध्यायः। श्रीशुक उवाच। तस्यां विदर्भो जनयत्पुत्रौ नाम्ना कुशक्रथौ, तृतीयं रोमपादं च विदर्भकुलनन्दनं। रोमपादसुतो बभ्रुर्बभ्रोः कृतिरजायत, उशिकस्तत्सुतस्तस्माच्चेदिश्चैद्यादयो नृप। क्रथस्य कुन्तिः पुत्रो भूद्धृष्टिस्तस्याथ निर्वृतिः, ततो दशार्हो नाम्ना भूत्तस्य व्योमस्सुतस्ततः। जीमूतो विकृतिस्तस्य यस्य भीमरथः सुतः, ततो नवरथः पुत्रो जातो दशरथस्ततः। करम्भिः शकुनेः पुत्रो देवरातस्तदात्मजः, देवक्षत्रस्ततस्तस्य मधुः कुरुवशादनुः। पुरुहोत्रस्त्वनोः पुत्रस्तस्यायुः सात्वतस्ततः, भजमानो भजिर्दिव्यो वृष्णिर्देवावृधोन्धकः। सात्वतस्य सुताः सप्त महाभोजश्च मारिष, भजमानस्य निम्लोचिः किङ्किणो दृष्टिरेव च। एकस्यामात्मजः पत्न्यामन्यस्यां च त्रयः सुताः, शताजिच्च सहस्राजिदयुताजिदिति प्रभो। बभ्रुर्देवावृधसुतस्तयोः श्लोकौ पठन्त्यमु, यथैव शृणुमो दूरात् सम्पश्यामस्तथान्तिकात्। बभ्रुश्रेष्ठो मनुष्याणां देवैर्देवावृधः समः, पुरुषाः पञ्चषष्टिश्च षट्सहस्राणि चाष्ट च। ये मृतत्वमनुप्राप्ता बभ्रोर्देवावृधादपि, महाभोजोऽपि धर्मात्मा भोजा आसंस्तदन्वये। वृष्णेः सुमित्रः पुत्रो भूद्युधाजिच्च परन्तप, शिनिस्तस्या न मित्रश्च निम्नो भूदनमित्रतः। सत्राजितः प्रसेनश्च निम्नस्याप्यासतुः सुतौ, अनमित्रसुतो योऽन्यः शिनिस्तस्याथ सत्यकः। युयुधानः सात्यकिर्वै जयस्तस्य कुणिस्ततः, युगन्धरो न मित्रस्य वृष्णिः पुत्रो परस्ततः। श्वफल्कश्चित्ररथश्च गान्धिन्यां च श्वफल्कतः, अक्रूरप्रमुखा आसन् पुत्रा द्वादश विश्रुताः। आसङ्गः सारमेयश्च मृदुरो मृदुविद्गिरिः, धर्मवृद्धः सुकर्मा च क्षेत्रोपेक्षोरिमर्दनः। शत्रुघ्नो गन्धमादश्च प्रतिबाहुश्च द्वादश, तेषां स्वसा सुचिराख्या द्वावक्रूरसुतावपि। देववानुपदेवश्च तथा चित्ररथात्मजाः, पृथुर्विदुरथाद्याश्च बहवो वृष्णिनन्दनाः। कुकुरो भजमानश्च शुचिः कम्बलबर्हिषः, कुकुरस्य सुतो वह्निर्विलोमातनयस्ततः। कपोतरो मातस्यानुः सखा यस्य च तुम्बुरुः, अन्धको दुन्दुभिस्तस्मादरिद्योतः पुनर्वसुः। तस्याहुकश्चाहुकी च कन्या चैवाहुकात्मजौ, देवकश्चोग्रसेनश्च चत्वारो देवकात्मजाः। देववानुपदेवश्च सुदेवो देववर्धनः, तेषां स्वसारः सप्तासन् धृतदेवादयो नृप। शान्तिदेवोपदेवा च श्रीदेवा देवरक्षिता, सह देवा देवकी च वसुदेव उवाहताः। कंसः सुनामा न्यग्रोधः कङ्कः शङ्कुः सुहुस्तथा, राष्ट्रपालोऽथ सृष्टिश्च तुष्टिमानौग्रसेनयः। कंसा कंसवती कङ्काशुरभूराष्ट्रपालिका, उग्रसेन दुहितरो वसुदेवानुजस्त्रियः। शूरो विदुरथादासीद् भजमानः सुतस्ततः, शिनिस्तस्मात् स्वयं भोजो हृदि कस्तत्सुतो मतः। देवबाहुः शतधनुः कृतवर्मेति तत्सुताः, देवमीढस्य शूरस्य मारिषा नाम पत्न्यभूत्। तस्यां स जनयामास दशपुत्रान् कल्मषान्, वसुदेवं देवभागं देवश्रवसमानकं। सृञ्जयं श्यामकं कङ्कं शमीकं वत्सकं वृकं, देवदुन्दुभयो नेदुरानकायस्य जन्मनि। वसुदेवं हरिस्थानं वदन्त्यानकदुन्दुभिं, पृथा च श्रुतदेवा च श्रुतकीर्तिश्रुतश्रवाः। राजाधिदेवी चैतेषां भगिन्यः पञ्चकन्यकाः, कुन्तेः सख्युः पिता शूरो ह्यपुत्रस्य पृथामदात्। सापदुर्वाससो विद्यां देवहूतिं प्रतोषितात्, तस्या वीर्यपरीक्षार्थमाजुहाव रविं शुचिं। तदैवोपागतं देवं वीक्ष्य विस्मितमानसा, प्रत्ययार्थं प्रयुक्ता मे याहि देव क्षमस्व मे। अमोघं दर्शनं देवी आधित्से त्वयि चात्मजम्, योनिर्यथा न दुष्येत कर्ताहं ते सुमध्यमे। इति तस्यां स आधाय गर्भं सूर्यो दिवं गतः,
सद्यः कुमारः संजग्ने द्वितीय इव भास्करः तं सात्यजन्नदीतो ये कृच्छ्राल्लोकस्य बिभ्यति प्रपितामहस्तामुवाह पाण्डुर्वै सत्यविक्रमः श्रुतदेवां तु कारुषो वृद्धशर्मा समग्रहीत् यस्यामभूद्दन्तवक्त्र ऋषिशप्तोदिते सुतः कैकेयो धृष्टकेतुश्च श्रुतकीर्तिमविन्दत सन्तर्दनादयस्तस्य पञ्चासन् कैकयाः सुताः राजाधिदेव्यामावन्त्यौ जयसेनो जनिष्ठः दमघोषश्चेदिराजः श्रुतश्रवसमग्रहीत् शिशुपालः सुतस्तस्याः कथितस्तस्य सम्भवः देवभागस्य कंसायां चित्रकेतुबृहद्बलौ कंसवत्यां देवश्रवसः सुवीर इषुमांस्तथा कङ्कायामानकाज्जातः सत्यजित्पुरुजित्तथा सृञ्जयो राष्ट्रपाल्यां च वृषदुर्मर्षणादिकान् हरिकेशहिरण्याक्षौ शूरभूम्यां च श्यामकः मिश्रकेश्यामप्सरसि वृकादीन्वत्सकस्तथा तक्षपुष्करशालादीन् दुर्वार्क्ष्यां वृक आदधे सुमित्रार्जुनपालादीन् छमीकात्तु सुदामिनी कङ्कश्च कर्णिकायां वै ऋतधामजयावपि पौरवीरोहिणी भद्रा मदिरारोचना इला देवकी प्रमुखा आसन् पत्न्य आनकदुन्दुभेः बलं गदं सारणं च दुर्मदं विपुलं ध्रुवं वसुदेवस्तु रोहिण्यां कृतादीनुदपादयत् सुभद्रो भद्रवाहश्च दुर्मदो भद्र एव च पौरव्यास्तनया ह्येते भूताद्या द्वादशाभवन् नन्दोपनन्दकृतकशूराद्या मदिरात्मजाः कौसल्या केशिनं त्वेकमसूतकुलनन्दनं रोचनाया मतो जाता हस्तहेमाङ्गदादयः इलायामुरुवल्कादीन् यदुमुख्या न जीजनत् विपृष्ठो धृतदेवायामेक आनकदुन्दुभेः शान्तिदेवात्मजा राजन् श्रमप्रतिश्रुतादयः राजानः कल्पवर्षाद्या उपदेवासुतादश वसुहंससुवंशाद्याः श्रीदेवायास्तु षट्सुताः देवरक्षितया लब्धा नवचात्रगदादयः वसुदेवः सुता नष्टा वादधे सह देवया पुरुविश्रुतमुख्यांस्तु साक्षाद्धर्मो वसूनिव वसुदेवस्तु देवक्यामष्टपुत्रा न जीजनत् कीर्तिमन्तं सुषेणं च भद्रसेनमुदारधीः ऋजुं सम्मर्दनं भद्रं सङ्कर्षणमहीश्वरम् अष्टमस्तु तयोरासीत् स्वयमेव हरिः किल सुभद्रा च महाभागा तव राजन् पितामही यदा यदेह धर्मस्य क्षयो वृद्धिश्च पाप्मनः तदा तु भगवानीश आत्मानं सृजते हरिः न ह्यस्य जन्मनो हेतुः कर्मणो वा महीपते आत्ममायां विनेशस्य परस्य द्रष्टुरात्मनः यन्माया चेष्टितं पुंसः स्थित्युत्पत्त्यप्ययाय हि अनुग्रहस्तन्निवृत्तेरात्मलाभाय चेष्यते अक्षौहिणीनां पतिभिरसुरैर्नृपलाञ्छनैः भुव आक्रम्यमाणाया अभाराय कृतोद्यमः कर्माण्यपरिमेयाणि मनसापि सुरेश्वरैः सह सङ्कर्षणश्चक्रे भगवान् मधुसूदनः कलौ जनिष्यमाणानां दुःखशोकतमोनुदम् अनुग्रहाय भक्तानां सुपुण्यं व्यतनोद्यशः यस्मिन् सत्कर्णपीयूषे यशस्तीर्थवरे सकृत् श्रोत्राञ्जलिरुपस्पृश्य धुनुते कर्मवासनां भोजवृष्ण्यन्धकमधुशूरसेनदशार्हकैः श्लाघनीये हितः शश्वत् कुरु सृञ्जय पाण्डुभिः स्निग्धस्मिते क्षितोदारैर्वाक्यैर्विक्रमलीलया नृलोकं रमयामास मूर्त्या सर्वाङ्गरम्यया यस्याननं मकरकुण्डलचारुकर्णभ्राजत्कपोलसुभगं सविलासहासं नित्योत्सवं न तत्रुपुर्दृशिभिः पिबन्त्यो नार्यो नराश्च मुदिताः कुपिता निमेश्च जातो गतः पितृगृहाद्व्रजमेधितार्थो हत्वा रिपून् सुतशतानि कृतोरुदारः उत्पाद्यतेषु पुरुषः क्रतुभिः समीजे आत्मानमात्मनिगमं प्रथयञ्जनेषु पृथ्व्याः स वै गुरुभरं क्षपयन् कुरूणामन्तः समुत्थकलिना युधि भूपचं वः दृष्ट्या विधूय विजये जयमुद्विघोष्य प्रोच्योद्धवाय च परं समगात् स्वधाम। इति श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्र्यां पारमहंस्यां संहितायां
नवमस्कन्धे श्रीसूर्यसोमवंशानुकीर्तने यदुवंशानुकीर्तनं नाम चतुर्विंशोऽध्यायः। इति नवमस्कन्धः समाप्तः। हरिः ओं तत्सत्।